अभिवादये अहमस्मि गवीषद् द्विवेदी अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे आदौ प्रमुखवार्ताः। राष्ट्रं सम्बोधयन् प्रधानमन्त्री भारतीयसेनायाः शौर्यं पराक्रमं च प्रणतवान्। असौ उक्तवान् यत् पाकिस्तानेन सह केवलम् आतङ्कवादे पाकाधिकृतकश्मीरे चैव भविष्यति वार्ता। आतङ्कवादं च विरुध्य प्रवर्तमानमेव स्थास्यति भारतस्य सङ्घर्षः। सिन्दूराभियानं वर्तमाने स्थगितं। प्रधानमन्त्रिणः मोदिनः सर्वथा स्पष्टम् अस्ति कथनं भारते आतङ्क्याक्रमणं भवति तर्हि तथैव भविष्यति तत्समाधानम् अपि। परमाणुपराणि भीतिवचनानि कथमपि न सहिष्यते भारतम्। भारत-पाकिस्तान-देशयोः मध्ये सैन्यसञ्चालन-महानिदेशकस्तरे वार्तायां शान्तिं विधातुम् अभवत् सहमतिः। अग्रिमक्षेत्रेभ्यः सेनासङ्ख्याम् अल्पां विधातुं तात्कालिकोपायेषु स्यात् उभयोः पक्षयोः विचारः। संयुक्तराज्य अमेरिका चीनदेशयोः वाणिज्यिकसङ्घर्षविरामेण वैश्विकनिवेशपटले तीव्रता, किन्तु अनिश्चयस्थितिः अस्ति प्रवर्तमाना। मे मासस्य 17 दिनाङ्कात् पुनः स्युः IPL इत्येतस्याः क्रीडायाः शेषद्वन्द्वानि। भारत-पाकदेशयोः सङ्घर्षात् स्थगितानि आसन् द्वन्द्वानि। जून मासस्य 3 दिनाङ्के स्यात् अन्तिमा निर्णायिका स्पर्धा। एप्रिल् मासस्य 22तमे दिनाङ्के पहलगाम इत्यत्र जातस्य आतङ्क्याक्रमणस्य अनन्तरं निर्दोषनागरिकेभ्यः न्यायार्थं सिन्दूराभियानं प्रवर्तितं गतम्। अभियानस्य एतस्य सफलतायाः अनन्तरं प्रधानमन्त्री राष्ट्रं समबोधयत्। असौ संसूचितवान् यत् भारतीयसेनया स्वीयक्षमता प्राविधिकश्रेष्ठता च विश्वस्य समक्षं प्रमाणिता। प्रधानमन्त्री स्वीयसम्बोधने उक्तवान् एषः युगः युद्धस्य नास्ति न च आतङ्कवादस्य अस्ति। एतस्मिन् युगे यदि पाकिस्तानदेशः आत्मरक्षणं काङ्क्षते तर्हि आतङ्किसंरचनाः तेन समापनीयाः भवेयुः। अथ अधुना पाकिस्तानदेशेन सह यदि वार्ता भवेत् तर्हि वार्ता पाकाधिकृतकश्मीरे किञ्च आतङ्कवादे एव भवेत्। पाकिस्तान को अगर बचना है तो उसे अपने टेरर इंफ्रास्ट्रक्चर का सफाया करना ही होगा। इसके अलावा शांति का कोई रास्ता नहीं है। भारत का मत एकदम स्पष्ट है। टेरर और टॉक एक साथ नहीं हो सकते। टेरर और ट्रेड एक साथ नहीं चल सकते और पानी और खून भी एक साथ नहीं बह सकता। मैं आज विश्व समुदाय को भी कहूंगा, हमारी घोषित नीति रही है, अगर पाकिस्तान से बात होगी तो टेररिज्म पर ही होगी। अगर पाकिस्तान से बात होगी तो पाक ऑक्युपाइड कश्मीर POK उस पर ही होगी। प्रधानमन्त्री तत्रैव कथितवान् यत् आतङ्कवादं विरुध्य भारतं सर्वदा कठोरकार्याचरणं कुर्यात्। अथ भारतं कथमपि परमाणुपराणि भीतिकथनानि नैव सहिष्यते। ऑपरेशन सिंदूर ने आतंक के खिलाफ लड़ाई में एक नई लकीर खींच दी है। एक नया पैमाना, न्यू नॉर्मल तय कर दिया है। पहला, भारत पर आतंकी हमला हुआ तो मुंह तोड़ जवाब दिया जाएगा। हम अपने तरीके से, अपनी शर्तों पर
जवाब देकर रहेंगे। हर उस जगह जाकर कठोर कार्रवाई करेंगे जहां से आतंक की जड़ें निकलती हैं। दूसरा, कोई भी न्यूक्लियर ब्लैकमेल भारत नहीं सहेगा। न्यूक्लियर ब्लैकमेल की आड़ में पनप रहे आतंकी ठिकानों पर भारत सटीक और निर्णायक प्रहार करेगा। तीसरा, हम आतंक की सरपरस्त सरकार और आतंक के आकाओं को अलग अलग नहीं देखेंगे। भारत-पाकिस्तानयोः मिथः स्थितिः अधुना सामान्या जायमाना अस्ति। सीमायाम् अपि शान्तिः तत्र श्रूयमाणा अस्ति। देशयोः मिथः सैन्यसञ्चालनमहानिदेशकस्तरे वार्ता अनुष्ठिता। तावत् जातायां पत्रकारवार्तायां पाकिस्तानेन सह संघर्षसम्बद्धाः सूचनाः ख्यापितं गताः। वायुसेनायाः सैन्यमहानिदेशकः एयर मार्शल पदासीनः ए.के. भारती इत्येषः उक्तवान् यत् अस्माकं युद्धम् आतङ्कवादस्य अथ आतङ्कवादिनां विरोधे अस्ति। अत एव प्रथमतया वयम् आतङ्कवादिनां केन्द्राणि आलक्ष्य एव आक्रमणं कृतवन्तः। ए.के. भारती इत्यस्य कथनमस्ति पाकिस्तानस्य या हानिः जाता तदर्थं पाकिस्तानदेशः स्वयं दोषी अस्ति इति। तत्रैव स्थलसेनायाः अभियानविभागीयः महानिदेशकः लेफ्टिनेंट जनरल राजीवः घई इत्यसौ कथितवान् यत् विगतेषु कतिपयवर्षेषु आतङ्कगतिविधीनां चरित्रे परिवर्तनं दृष्टिं गतम्। असौ कथितवान् यत् पहलगामपर्यन्तम् आगते सति आतङ्किकृत्यैः समन्वितः तदीयः पापघटः प्रपूर्णः जातः आसीत्। सिन्दूराभियानस्य सफलतामालक्ष्य भारतीय जनता पार्टी इति दलम् अद्य समग्रे देशे त्रिवार्णिकध्वजपरां यात्रां समायोजयति। एतस्मिन् अवधौ प्रधानमन्त्रिणः नरेन्द्रमोदिनः दृढनेतृत्वम् अथ सशस्त्रबलानां पराक्रमविषयः लोकेभ्यः ख्यापयिष्येते। मे मासस्य 23 दिनाङ्कं यावत् प्रवर्तमानायाः यात्रायाः माध्यमेन देशवासिषु राष्ट्रप्रेम्णः एकतायाः च भावना जागृता करिष्यते। अथ आतङ्कवादं विरुध्य देशस्य प्रतिबद्धता अपि लोकानां समक्षं प्रदर्शिता स्यात्। एषा यात्रा ग्रामेषु नगरेषु च व्यापकस्तरे सामाजिकाः च कार्यक्रमाः अपि आयोजिताः भवेयुः इति। पाकिस्तानदेशपक्षतः सततं सामाजिकसञ्जालपटलेषु भ्रामकानि वृत्तानि चलच्चित्राणि वा प्रसार्यन्ते। एवंविधे एकस्मिन् सन्देशे भारत-पाकिस्तानाभ्याम् अवाप्तायाः हानेः सन्दर्भे CNN इत्येतेन समवायेन एकं विवरणं प्रकाशितं। पत्रसूचनाकार्यालयस्य तथ्यसत्यापनदलेन एतत् पूर्णतः भ्रामकत्वेन प्रतिपादितम्। एतेन स्पष्टं लिखितं यत् भ्रामकानि वृत्तानि प्रसार्यमाणानि सन्ति येन जनेषु भ्रमस्थितिः सञ्जायमाना अस्ति। जम्मूकश्मीरस्य उपराज्यपालः मनोज सिन्हा हुतिङ्गतस्य जाकिर हुसैन इत्येतस्य खीरीस्थितस्य तदीये निवासस्थाने परिजनान् मिलितवान्। अथ असौ तत्र परिजनान् सम्मिल्य शोकं प्रकटितवान् अथ सर्वसम्भवसहायतायै च आश्वस्तवान्। भाजपा दलस्य प्रवक्ता संबित पात्रा उक्तवान् यत् प्रथमवारं विश्वे केनापि देशेन एकस्मिन् परमाणुपरे देशे प्रविश्य तदीयानि 11 वायवीयसंस्थात्राणि समापनस्य कार्यं कृतम्। सिन्दूराभियानमाध्यमेन पाकिस्तानदेशे आतङ्कपराणि स्थानानि न केवलं भ्रष्टानि अपितु आतङ्कवादं विरुध्य दृढः सन्देशः अपि तत्र प्रदत्तः। संयुक्तराज्यामेरिकादेशे वॉल स्ट्रीट इत्येतस्य 3 प्रमुखसूचकाङ्केषु अतिशयेन तीव्रता लक्षिता। संयुक्तराज्यामेरिका चीनदेशयोः मध्ये 90 दिवसेभ्यः वाणिज्यशुल्ककर्तनसहमत्या वैश्विकव्यापारयुद्धस्य पश्चात् अयं क्रमः सम्मुखम् आगतः यत्
तौ देशौ सोमवासरे घोषणां कृतवन्तौ यत् तौ आगामि 90 दिवसेभ्यः परस्परं कृतेषु उच्चेषु वाणिज्यव्यापारेषु क्षयं करिष्यतः इति। संयुक्तराज्य-अमेरिकादेशेन उक्तं यत् सः चीनदेशस्य आयातेषु शुल्कं 45% संक्षय्य 30% करिष्यति। चीनदेशेन अपि संयुक्तराज्य-अमेरिकादेशस्य उत्पादेषु शुल्कं 25% संक्षय्य 10% विधातुं घोषणा कृता। अस्य परिणामः अयं यत् निवेशकेषु किञ्चित् शान्तिकालः वर्तमानः अस्ति, यद्यपि अधुनापि निवेशपटले एतस्य प्रतीक्षा अस्ति यदयं शुल्कः कस्मिन् स्तरे निर्धारितः स्यात् इति। एतद्वर्षस्य IPL इत्येतस्याः स्पर्धायाः शेषद्वन्द्वानि मे मासस्य 17 दिनाङ्कात् पुनः समारब्धाः स्युः। एतानि सप्ताहावधये मे मासस्य 9 दिनाङ्के भारत-पाकिस्तान-देशयोः सङ्घर्षात् स्थगितानि आसन्। एतानि द्वन्द्वानि शेषद्वन्द्वानि 6 आयोजनस्थलेषु भवेयुः। तानि 6 आयोजनस्थलानि बेङ्गलूरु, जयपुर, दिल्ली, लखनऊ, मुम्बई, अहमदाबाद इत्येतानि सन्ति। अन्तिमा निर्णायिका क्रीडा जून मासस्य 3 दिनाङ्के भवेत्। विराट कोहली क्रिकेट निकषस्पर्धाभ्यः संन्यासस्य घोषणां कृतवान्। सः एतां सूचनां इंस्टाग्राम इति सामाजिकसञ्जालपटलमाध्यमेन प्रदत्तवान्। असौ स्वस्य भावुकसन्देशमाध्यमेन क्रिकेट निकषस्पर्धां प्रति स्वम् उत्साहम् अस्मात् प्रारूपात् यत् शिक्षितं स्वकीयां च 14 वर्षीयां भव्यां सफलयात्रां विवृतवान्। एतस्मात् प्राक् रोहित शर्मा अपि एतस्मात् प्रारूपात् संन्यासं गृहीतवान्। एवम् एकस्मिन् सप्ताहे एव भारतस्य द्वयोः विश्वप्रसिद्धदिग्गजक्रीडकयोः संन्यासेन तदीयप्रशंसकाः अप्रसन्नाः दृश्यन्ते। नेपालदेशे सोमवासरे बुद्धजयन्ती आचरितं गता। एतस्मिन् अवसरे काठमाण्डु इत्यत्र विभिन्नस्थानेषु जनाः प्राभातिकीः यात्राः सञ्चालितवन्तः। नेपालदेशस्य राष्ट्रपतिः रामचन्द्रपौडेलः, तस्य पत्नी सविता पौडेलः च सोमवासरस्य प्रातः बुद्धजयन्त्याः अवसरे काठमाण्डुस्थिते लखाङ्ग मठे भगवतः बुद्धस्य पूजनम् अथ बौद्धमठस्य च परिक्रमां कृतवन्तौ। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन् मङ्गलं भूयात्।